श्रीमद् रामायणे सुन्दरकाण्डे एकपञ्चाशः सर्गः। तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यम् अर्थवदव्यग्रः। तमुवाच दशाननम् अहं सुग्रीवसन्देशात् इह प्राप्तस्तवालयं राक्षसेन्द्रहरीशस्त्वां भ्राता कुशलमब्रवीत्। भ्रातुः समादेशं सुग्रीवस्य महात्मनः धर्मार्थोपहितं वाक्यम् इह चामुत्र चक्षमं। राजा दशरथो नाम रथकुञ्जरवाजिमान् पितेव बन्धुर्लोकस्य सुरेश्वरसमद्युतिः। ज्येष्ठस्तस्य महाबाहुः पुत्रप्रियकरप्रभुः पितुर्निदेशान्निष्क्रान्तः प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया चापि भार्यया। रामो नाम महातेजा धर्म्यं पन्थानमाश्रितः तस्य भार्या वने नष्टा सीतापतिमनुव्रता। वैदेहस्य सुधाराज्ञो जनकस्य महात्मनः समागमानस्तां देवीं राजपुत्रः सहानुजः। ऋष्यमूकम् अनुप्राप्तः सुग्रीवेण समागतः तस्य तेन प्रतिज्ञातं सीताया परिमार्गणं। सुग्रीवस्यापि रामेण हरिराज्यं निवेदितं ततस्तेन मृधे हत्वा राजपुत्रेण वालिनं। सुग्रीवस्तापितो राज्ये हैरिक्षाणां गणेश्वरः त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः। रामेण निहतः सङ्ख्ये शरण्येकेन वानरः स सीतामार्गणे व्यग्रः सुग्रीवः सत्यसङ्गरः। हरीन् सम्प्रेषयामास दिशः सर्वा हरीश्वरः तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्ते ह्यदच्चोपरि चाम्बरे। वैनतेयसमाः केचिदत्रा निलोपमा अनिलोपमाः। वैनतेयसमा केचित्तत्रा निलोपमाः असङ्गगतयः शीघ्रा हरिवीरा महाबलाः। अहं तु हनुमान् नाम मारुतस्य उरसः सुतः सीतायास्तु कृते तूर्णं शतयोजनमायतं समुद्रं लङ्घयित्वैव तां दिदृक्षोरिहागतः। भ्रमता च मया दृष्टा गृहे ते जनकात्मजा तद्भवान् दृष्टधर्मार्थः तपःकृतपरिग्रहः। परदारान् महाप्राज्ञ नोपरोद्धुं त्वमर्हसि न हि धर्मवृद्धेषु बह्वपायेषु कर्मसु मूलघादिषु सज्जन्ते बुद्धिमन्तो भवद्विधाः। कश्च लक्ष्मणमुक्तानां रामकोपानुवर्तिनां शराणामग्रदस्तातुं शक्तो देवासुरेष्वपि न चापि त्रिषु लोकेषु राजन् विद्येत कश्चन। राघवस्य व्यलीकम्यः कृत्वा सुखम् अवाप्नुयात् तत्रिकालहितं वाक्यं धर्म्यमर्थानुपन्थि च। मन्यस्व नरदेवाय जानकी प्रतिदीयतां दृष्टा हीयं मया देवी लब्धं यदिह दुर्लभम्। उत्तरं कर्म यच्छेषं निमित्तं तत्र राघवः लक्षितेयं मया सीता तथा शोकपरायणा। गृह्ययां नाभिजानासि पञ्चास्यामिव पन्नगीं
नेयं जरयितुं शक्या सासुरैरमरैरपि संसृष्टमत्यर्थं भुक्तमन्नमिवौजसा तपःसन्धावलप्तस्ते योऽयं धर्मपरिग्रहः न स नाशयितुं न्याय आत्मप्राणपरिग्रहः अवद्यतां तपोभिर्यां भवान् समनुपश्यति आत्मनः सासुरैर्देवैर्हेतुस्तत्राप्ययं महान् सुग्रीवो न हि देवोऽयं नासुरो न च राक्षसः न दानवो न गन्धर्वो न यक्षो न च पन्नगः हरीश्वरो हि सुग्रीवो राघवः स तु मानुषः तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि न तु धर्मोपसंहारम् अधर्मफलसंहितं तदेव फलमन्वेति धर्मच्च अधर्मनाशनः प्राप्तं धर्मबलं तावत् भवता नात्र संशयः फलमस्याप्यधर्मस्य क्षिप्रमेव प्रपत्स्यसे जनस्थानवधं बुद्ध्वा वालिवधं तथा रामसुग्रीवसख्यं च बुद्ध्यस्व हितमात्मनः कामं कल्वहमप्येकः सवाजिरतकुञ्जरा लङ्कां नाशयितुं शक्तः तस्यैष तु न निश्चयः रामेण हि प्रतिज्ञातं हैरिक्षगणसन्निधौ उत्सादनममित्राणां सीतायैस्तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयादन्यः किं पुनस्त्वद्विधो जनः यां सीतेति अभिजानासि येयं तिष्ठति ते वशे कालरात्रीति तां विद्धि सर्वलङ्काविनाशिनीं तदलं कालपाशेन सीता विग्रहरूपिणा स्वयं स्कन्धावसक्तेन क्षमम् आत्मनि चिन्त्यतां सीतायास्तेजसा दग्धां रामकोपप्रपीडितां दह्यमानामिमां पश्य पुरीं साटप्रतोलिकां स्वानि मित्राणि मन्त्रींश्च न्यादीन् भ्रातॄन् सुतान् हितान् भोगान् दारां च लङ्कां च मा विनाशमुपानय सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य सबूतान् सचराचरान् पुनरेव तथा स्रष्टुं शक्तो रामो महायशाः देवासुरनरेन्द्रेषु यक्षरक्षो गणेषु च विद्याधरेषु सर्वेषु गन्धर्वेषु रगेषु च सिद्धेषु किन्नरेन्द्रेषु पतत्रिषु च सर्वतः सर्वभूतेषु सर्वत्र सर्वकालेषु नास्ति सः यो रामं प्रतियुध्येत विष्णुतुल्यपराक्रमं सर्वलोकेश्वरस्यैवं कृत्वा विप्रियमीदृशं रामस्य राजसिंहस्य दुर्लभं तव जीवितं देवा च दैत्या च निशाचरेन्द्र गन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ता समरेषु सर्वे ब्रह्मा स्वयंभूचतुराननो वा रुद्रस्त्रिनेत्रस्त्रिपुरान्तको वा इन्द्रो महेन्द्रसुरनायको वा त्रातुं न शक्ता युधि रामवद्यं ससौष्ठवोपेतमदीनवादिनः कपेर्निशम्याप्रतिमोप्रियं वचः दशाननः
इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे एकपञ्चाशत् सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।